सुप्रभातम्। गतवर्गे वयम् अन्वयक्रमे तृतीयचतुर्थपाठयोः अन्वयं दृष्टवन्तः। अस्मिन् वर्गे वयं अभ्यासं कुर्मः। कर्मणि प्रयोगम् आधृत्य अभ्यासान् कुर्मः। ततः पूर्वं प्रार्थनां कुर्मः। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। ब्रवीमि संस्कृतं वाचा, ध्यायामि संस्कृतं हृदा, कुर्वे सेवाञ्च कायेन वन्दे संस्कृतमातरम्। यो नरः संस्कृतौ व्योम्नि ह्यालयं रमते मुदा, संस्कृतिं चैव संस्कारं विन्दते नात्र संशयः। सर्वेषां हार्दं स्वागतम्। अद्य आदौ कण्ठपाठं कृत्वा अनन्तरम् अभ्यासान् कुर्मः। तत्र कण्ठपाठे धातुरूपाणि तुदु धातोः परस्मैपदी आत्मनेपदी एवम् उभयत्र रूपाणि कथं भवन्ति इति पश्यामः। सर्वेपि हस्तम् उत्तोलयन्तु इति प्रार्थना। कोहं महोदय, कैन यू हियर मी? हरि ओम्। अस्तु, अनन्तरम् अवकाशं कल्पयामि। कृष्णमूर्ति महोदय। आम् आम् भगिनी। राम राम राम। राम राम राम। तुदु धातोः लट् लकार परस्मैपदरूपाणि। तुद् धातोः लट् लकार परस्मैपदरूपाणि। तुदति तुदतः तुदन्ति, तुदति तुदतः तुदन्ति, तुदसि तुदथः तुदथ, तुदसि तुदथः तुदथ, तुदामि तुदावः तुदामः। तुदामि तुदावः तुदामः। अग्रिममपि। तुद् धातोः लृट् लकार परस्मैपदरूपाणि। तुद् धातोः लुट् लकार परस्मैपदरूपाणि। तोत्स्यति तोत्स्यतः तोत्स्यन्ति, तोत्स्यति तोत्स्यतः तोत्स्यन्ति, तोत्स्यसि तोत्स्यथः तोत्स्यथ, तोत्स्यसि तोत्स्यतः तोत्स्यतः थ, तोत्स्यामि तोत्स्यावः तोत्स्यामः। तोत्स्यामि तोत्स्यावः तोत्स्यामः। धन्यवादः महोदय। अग्रे कोहं महोदय। नमो राम नमः राम गुरुजी। राम। नमो नमः। तुद् धातोः लोट् लकार परस्मैपदरूपाणि। तुद् धातोः लोट् लकार परस्मैपदरूपाणि। तुदतु तुदतात् तुदतां तुदन्तु, तुदतु तुदतात् तुदतां तुदन्तु, तुद तुदतात् तुदतं तुदत, तुदतु दतात् तुदतं तुदत, तुदानि तुदाव तुदाम। तुदानि तुदावत् तुदाम। अग्रिममपि। तुद् धातोः लङ् लकार परस्मैपदरूपाणि। तुद् धातोः लङ् लकार परस्मैपदरूपाणि। अतुदत् अतुदताम् अतुदन्, अतुदत् अतुदताम् अतुदन्, अतुदः अतुदतम् अतुदत, अतुदः अतुदतम् अतुदत, अतुदम् अतुदाव अतुदाम। अतुदम् अतुदाव अतुदाम। धन्यवादः महोदय। धन्यवादः भगिनी। अग्रे स्वर्णा भगिनी। राम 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 भगिनी। राम राम राम।
तुद् धातोः विधिलिङ्लकारपरस्मैपदरूपाणि तुद् धातोः विधिलिङ्लकारपरस्मैपदरूपाणि तुदेतां तुदेयुः तुदेतां तुदेयुः तुदेः तुदेतं तुदेत तुदेः तुदेतं तुदेत तुदेयं तुदेव तुदेम तुदेयं तुदेव तुदेम। अग्रे आत्मनेपदरूपाणि पश्यामः। तुद् धातोः लट्लकार आत्मनेपदरूपाणि तुद् धातोः लट्लकार आत्मनेपदरूपाणि तुदते तुदेते तुदन्ते तुदेते तुदते तुदेते तुदन्ते तुदसे तुदेथे तुदध्वे तुदसे तुदेथे तुदध्वे तुदे तुदावहे तुदामहे तुदे तुदावहे तुदामहे। धन्यवादः भगिनी। धन्यवादः। सुब्रह्मण्यन् महोदय। राम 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 भगिनी। राम राम राम। तुद् धातोः लृट्लकार आत्मनेपदरूपाणि तुद् धातोः लृट्लकार आत्मनेपदरूपाणि तोत्स्यते तोत्स्येते तोत्स्यन्ते तोत्स्यते तोत्स्येते तोत्स्यन्ते तोत्स्यसे तोत्स्येथे तोत्स्यध्वे तोत्स्यसे तोत्स्येथे तोत्स्यध्वे तोत्स्ये तोत्स्यावहे तोत्स्यामहे तोत्स्ये तोत्स्यावहे तोत्स्यामहे। तुद् धातोः लोट्लकार आत्मनेपदरूपाणि तुद् धातोः लोट्लकार आत्मनेपदरूपाणि तुदतां तुदेतां तुदन्तां तुदतां तुदेतां तुदन्तां तुदस्व तुदेथां तुदध्वं तुदस्व तुदेथां तुदध्वं तुदै तुदावहै तुदामहै तुदै तुदावहै तुदामहै। धन्यवादः महोदय। धन्यवादः। अग्रे वेंकट नरसु महोदय। राम राम भगिनी। राम राम राम। तुद् धातोः लङ्लकार आत्मनेपदरूपाणि तुद् धातोः लङ्लकार आत्मनेपदरूपाणि अतुदत अतुदेताम् अतुदन्त अतुदत अतुदेताम् अतुदन्त अतुदथाः अतुदेथाम् अतुदध्वम् अतुदताः अतुदेथाम् अतुदध्वम् अतुदे अतुदावहि अतुदामहि अतुदे अतुदावहि अतुदामहि। तुद् धातोः विधिलिङ्लकार आत्मनेपदरूपाणि तुद् धातोः विधिलिङ्लकार आत्मनेपदरूपाणि तुदेत तुदेयातां तुदेरन् तुदेत तुदेयातां तुदेरन् तुदेथाः तुदेयाथां तुदेध्वम् तुदेताः तुदेताः तुदेयाथां तुदेध्वम् तुदेव तुदेय तुदेवहि तुदेमहि तुदेय तुदेवहि तुदेमहि। धन्यवादः भगिनी। धन्यवादः महोदय। एवं तुद् धातोः परस्मैपद आत्मनेपदरूपाणि ज्ञातवन्तः। एतेषां धातूनाम् अभ्यासं रूपाणि कथं भवन्ति इति अस्माकं ज्ञानं भवतु। तेन वाक्यरचनां कर्तुं सुलभं भवति। अग्रे अभ्यासार्थं गच्छामः। सर्वेपि यदि हस्तम् उत्तोलयन्ति तर्हि किम् अभ्यासः भवति। तत्र आदौ पूर्वं वयं
कर्मणि रूपाणि ज्ञातवन्तः, तस्यैव किञ्चित् पुनरावर्तनम् इव कुर्मः, अनन्तरम् अभ्यासान् पश्यामः। तत्र क्रियापदं दत्तमस्ति, ततः कर्मणि रूपाणि कथं भवति इति वक्तव्यं। लट् लकारे कथं भवति, लङ्गि कथं, लोटि कथं भवति इति वक्तव्यं। स्वर्णा भगिनी। हरि ओं भगिनि। हरि ओम्। खादति प्रदत्तानां क्रियापदानां कर्मणि रूपाणि लिखत। खादति, खाद्यते, अखाद्यत, खाद्यत। पृच्छति, पृच्छते, अपृच्छत, अपृच्छताम्। अपृच्छताम् इति भवति वा? लोट् लकार। अपृच्छत, पृच्छताम्, पृच्छताम्। श्रूयते, अश्रूयत, श्रूयताम्। ददति, दद्यत्, दीयते, अदीयत, दीयताम्। जानाति। ज्ञायते, अज्ञायत, ज्ञायताम्। स्पृश्यति, स्पृशति, स्पृश्यते, अस्पृश्यत, स्पृशताम्। आह्वयति, आह्वयते, आह्वयति, आह्वयते, आह्वयति, आहूयते, लङ् लकारे आहूयत, आहूयत, आहूयत। सम्यक् भगिनी। आहूयते, आहूयत। धन्यवादः। तत्र यदा वयं किं कर्मणि प्रयोगं कुर्मः, तत्र यत्र यकारः भवति तत्र सम्यक् उच्चारणीयं, स्पृश्यताम् इति। एवमेव आह्वयति, हू धातुः, अतः आहूयते इति, आङ् इति उपसर्गः। आहूयते, आहूयत, आहूयताम् इति रूपाणि भवन्ति। अग्रे पश्यामः। तत्र किम् उदाहरणम् एकं दर्शितमस्ति, तदनुगुणम् इतरेषां क्रियापदानां रूपाणि कथं भवन्ति इति वक्तव्यम्। अमृतारां भगिनी। राम राम भगिनी। राम राम राम। पठति, पठ्यते, ज्ञायते, हश्यते, दृश्यते, श्रूयते, वन्द्यते, सह्यते। भगिनी, this one विद्यते, विद्यते, सम्यक्। वृत्यते, कम्प्यते। कम्प्यते, सम्यक्। धन्यवादः भगिनी। धन्यवादः। अत्र विद् धातोः विद्यते इत्येव भवति, अतः अत्र किं रूपेषु परिवर्तनं नास्ति। अत्र विद् सत्तायाम् इति धातुः, अतः विद्यते इत्येव। तत्र आत्मनेपदीरूपमपि विद्यते इति, कर्मणि अपि विद्यते इत्येव रूपं भवति। अग्रे पार्वती भगिनी। अगच्छत्, अगम्यत, अनमत्, अनम्यत, अरक्षत्, अरक्ष्यत, आरोदत्, अरोदीत्, अरुद्यत, सम्यक्। अददात्, अददात्, अदद्य, I don't know ma'am. लटि कथं भवति रूपं? दा धातोः दीयते, अदीयत। सम्यक्, अदीयते। ओके। अग्रे ऐद्यते, ऐच्छते,
ऐद्यता ओके थोड़ा थोड़ा कञ्चित् कष्टमस्ति कष्टमस्ति किं योजनीयं सामान्यतया कर्मणि प्रयोगे यकारः भवति कुत्र भवितुम् अर्हति यकारः अत्र अग्रस्येत अग्रस्यत अग्रस्यत अश्लाघ्यत असूच्यत अभक्ष्यत सम्यक् एवं धन्यवादः भगिनी धन्यवादः एवम् अतः आदौ धातुरूपाणाम् अभ्यासः क्रियते यदि धातुरूपाणां किञ्चित् एवं कर्तरीरूपाणि एवं भवन्ति कर्मणि एवं भवन्ति इति ज्ञायते चेत् भवन्तः स्वयं वाक्ये परिवर्तनमपि कर्तुं शक्नुवन्ति अग्रे लोट्लकारे रञ्जनी भगिनी राम राम भगिनी राम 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 खादतु खाद्यताम् क्रीडतु क्रीड्यताम् पृच्छतु पृच्छ्यताम् जिघ्रतु जिघ्र्यताम् जिघ्रतु धातुः कः जिघ्रत् घ्रा धातुः गा इधर फोर्थ गा यस जिघ्रतु ग्राह्यताम् घ्रायताम् घ्रायताम् ओके नेक्स्ट वन उत्तिष्ठतु उत्तिष्ठताम् सॉरी उत्तिष्ठ्यताम् उत्थीयताम् अग्रे नेक्स्ट वन उत्थीयताम् ताडयतु ताड्यताम् प्रेष्यतु प्रेष्यताम् प्रक्षालयतु प्रक्षालयताम् प्रविशतु प्रविश्यताम् अनुभवतु अनुभविष्यताम् अनुभव्यताम् धातुः कः भवति धातुः कः अनुभव नो व्हाट इज द धातु ऑफ भवति भूधातुः भूधातु देन व्हाट इज द कर्मणि लट्लकार रूप भूयते in the same way okay अनुभवतु अनुभूयते अनुभूयताम् ओके अनुभूयताम् सम्यक् धन्यवादः भगिनी थैंक यू अत्र प्रक्षालयतु इत्यत्र प्रक्षाल्यताम् इति भवति प्रक्षालयताम् इति नास्ति अन्यत्र जिघ्रतु इत्यत्र घ्रा धातुः धातोः एव किं तत्र यकारः योज्यते इति अस्माभिः ज्ञातं सो फॉर धातु ओन्ली द next step happens so घ्रायताम् and also here उत्तिष्ठतु ut is upasarga and stha dhatu tishtati is the kartari latlakara rupa the karmani rupa will be sthiyatam in lotlakara so uthiyatam it will happen like that so next रम्या भगिनी राम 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 लिखति लिख्यते पठति पठ्यते so you have to tell the dhatu and karmani rupa पठ धातु पठ्यते त्यजति त्यज धातु त्यज्यते जयति जी धातु जीयते नयति नी धातु नीयते
भाषते भाषादो भाष्यते इच्छति इच्छदादो इच्छ्यते शुद्धं वा महोदय आम् इषु धातु इष्यते बाधते बाधदादो बाध्यते उप्यति उप्यति कुप्तादो कुप् उप्यते उप्यते करोति कृदादो क्रियते कंपते कंपदादो कंप्यते कंप्यते सम्यक् धन्यवादः महोदय धन्यवादः सो अत्र यदा कृ धातोः रूपाणि वदामः क्रियते इति दीर्घः मास्तु इफ् वी से क्रियते क्री दीर्घ देन् द क्रीणाति the word क्रीणाति is there no क्रीणाति इत्यस्यापि कर्मणि रूपं क्रियते इति दीर्घः भवति अतः कृ धातोः क्रि इति ह्रस्वम् उच्चारयामः and here इच्छति इषु इच्छायाम् is the root अतः इष्यते इति भवति अत्र कुप्यति मीनिंग इज टू एंग्री इति अर्थः भाषते टू टॉक जयति टू विन अन्यत्र प्रायः क्लेशः नास्ति इति मन्ये अग्रे गच्छामः विद्या भगिनी सीटी विद्या के राम राम भगिनी राम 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 अरोचत रुच धातु रुच्यते रुच्यते is lat here you have to tell lung अहं न जानामि भगिनी अरुच्यत अरुच्यत अपेक्षत वा अपैक्षत वा अत्र तत्र अप इति उपसर्गः ऐक्षत इति किं लङि रूपम् अतः सन्धिः भवति अपैक्षत इष् धातु वा ईक्षते इति क्रियापदं भवति अपैक्षत अहं न जानामि भगिनी अस्तु दर्शयामि अनुवदतु अप प्लस ईक्ष अपैक्ष्यत आसीत् अस् धातु असा अभूयत अगृह्णात् गृह धातु ग्रह धातु अगृह्ण्यत अगृह्यत अकम्पत कंप धातु अकम्प्यत अगायत गी धातु वा गा धातु अहं न जानामि गई धातु अगायत अगीयत वा अगीयत अपचत पच धातु अपच्यत अवन्दत वन्द धातु अवन्द्यत सम्यक् धन्यवादः भगिनी धन्यवादः भगिनी सो अत्र अगायत इस् गै शब्दे धातु इस् गै शब्दे सो in karmani latlakara the gai becomes ikara giyata giyate in karmani latlakara form will be giyate lung will be agiyata and asudhatoh क्वचित् किं रूपाणि as bhu dhatu only
we can see for Lit Lakara also the rupas are like Bhavishyati, Bhavishyatah, Bhavishyanti in Kartari. In the same way, Karmani also the forms will be same. So Asudhatoho Kvachit Bhudhatoho Yatha Rupani Santi Tathaiva Rupani Bhavanti. Apaikshata. So this is Ikshadhato. Ikshate, Ikshete, Ikshante. The Kartari forms will be like that. And here Apa is Upasarga. So Apa, Akara and Ikara. We have to join and we do the Sandhi. So I, it will become I. Apaikshata iti Langlakaraha. Apaikshyata iti Karmani Rupam. Grahadhatu. Grinhati iti bhavati. Ataha agrihyata. Kvachit, if you remember, the smr dhatu becomes smar, ar, it will become ar. So here the repha become ukara, agrihyata, like that. Agre. Amritaram Bhagini. Anyepi hastam uttolayanti chet. Ram Ram Ram. Ram Ram Ram. Yachatam, Yachdatu, Yachyatham. Didatu, Diyatham. Dhatu, kaha dhatu? Oh, that, samyak, Da dhatu. Dadatu, sorry, Dadatu, Diyatham, Pashyatu, Drishdatu, Drishyatam, Save Datu, Sevyatam, Lankatham, Lanki. It's also I couldn't understand, Ji. Lankyatham. Lankya, oh, sorry. Lang Datu, Lankyatham, Daratu, Dir Datu, Dir. Dhru dhatu. Dhru Datu, Driyatham, Mil Datu, Miliyatham, Milyatam. Smrudatu, Milyatham, Smrudatu, Smaryatham. Samyak. Dhanyavadah Bhagini. Dhanyawad. Lang, what is the meaning? No? What? Lang. Langhate. Hanuman Samudram Langhate. Oh, okay. Thank you. Astu. Dhanyavadah. Dhanyawad. So if you observe here, Dhru and Smr, both the dhatus ends with Rikara. But there is a difference in Karmani. So here for Dharati, it will become Dhri. But for Smarati, it will become Ar, Smaryatam, Smaryate, like that. For Kru Dhatu also, Kru Dhatu, Kriyatam, as Dhru Dhatu form is there, like that, Kriyatam. Sometimes it will become Repha and sometimes it will become Ar. Agre. Atra Kriyapadani Santi. Kriyapadanam Adau Dhatum Punaha Upasargam Dhatum Cha Vibhagam Kritva Anantaram Karmani Kim Rupam Bhavati iti Vaktavyam. Urmila Bhagini. Namo Namaha. Namo Namaha. Pra plus pat. Karmani is prapatyate. Prapatyate. Some plus drish. Some sandrishyate. Pranamati. Nam dhatu. Pra plus nam. Pranamati. Pranamatye. Namati. Namyate. Pranamati. Pranamyate. Paryasevata. Parya save. Parya plus save.
Pari, sorry, pari plus save. Paryasevyate. सेव्यते इति भवति वा? असेवत्. Oh. It is not lat Oh, lakara yeah. form. Yeah. Pari plus a plus save. Yeah, okay. Paryasevyate. No. Paryasevyata. Paryasevyate. No, sevyate is lat lakara, but here sevata it is lang lakara. Oh, okay. So paryasevyata. Paryasevyata. Upavishati, upa plus vish. Upavishyate. Upavishyata. Vishyate is samyak. Okay. The next one I can't see. Anvasarat. Oh, Anvasarat is there are two Yes. upasarga. Anu is upasarga. Anu is upasarga. Oh, anu plus ba plus sarat. Only Anu. single upasarga is there. That is anu. Okay. Anu. Sarat is sarat. Sar. Sar. Sru dhatu. Oh, sru. Anu plus sru. So, anu plus a plus sru. Anvasru. Anvasruyata. So, anvasriyata. Anvasriyata. So, ikara there. Yes. Anvasriyata. Anvasriyata. उत्तमः प्रयत्नः भगिनी. धन्यवादः. धन्यवादः महोदय. So here the anu srugatau is the dhatu. Anu is upasarga. So as we have seen dhru dhatu, dhriyatam, adhriyata, it will become ir. So here also anvasriyata iti bhavati. Atra upavishati upavishyate iti bhavet. एकक्षणम् अग्रे गच्छामः. अत्र केवलं लट् रूपाणि एव न सन्ति. The all lat and lang both are mixed here. Amita Bhargav भगिनी. नमस्ते भगिनी. नमस्ते. पर्यपृच्छत्. परि प्लस पृच्छ धातु. So it becomes parya prichata prichayat parya prichayat prichyata prati plus gya nya. Yes. Prati plus nya. Prati nyayat आत्मनेपदी न्यायते. आंग प्लस नी will be आनायते. आनायत नयति कर्मणि नयते आंग नयते नीयते. So आनयति आनीयते. प्रति प्लस श्रृण श्रु प्रति प्लस श्रु प्रतिश्रूयते. वि प्लस स्मृ विस्मरयते. वि प्लस स्मृ
Tatra lang lakara form is there. So Vismarayat. Vismarayat. Vyasmaryata. Vyasmarayat. Vyasmarayat. Yan sandhi. Vyasmarayat. Samikshate. Sam plus iksha will become samikshate. Samyak. Dhanyavadah Bhagini. Dhanyavadah. So here the dhatu for the paryaprichat. So dhatu is prach dhatu. So will however the verb will become prichati, but dhatu is not prich. Dhatu is prach dhatu. And shruyate. Shru dhatu is there. So the ukara becomes dirgha. Shruyate. And here V plus smridhatu. Asmarat is the lung form. So ikara and akara. Ikara akara yoh sthane kim bhavati? Adau kaha sandhihi bhavati iti jnatavyam. Anantaram tatra yakaraha adeshaha asti. So ikarasya sthane yakarasya adeshaha bhavati tadanim yan sandhihi. So vyasmaryata. Yatra sandhehe avakashaha asti. In the same way here also paryaprichyata. There also pari ikara is there and aprichyata akara is there. So paryaprichyata iti rupam bhavati. Agre Annapurna Bhagini. Ram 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 Bhagini. Ram Ram Ram. Vi upasarga hru dhatuhu vyaharat. Viharati iti asti. Vyaharati. Upakarot upasargaha kru dhatuhu upakriyate parivartate pari upasargaha bru dhatuhu parivartyate vi upasarga parinamate vi upasarga pari upasarga nam dhatuhu parinamyate ni upasarga nirakaroti ni upasarga kru dhatuhu nirakriyate avanamati ava upasargaha nam dhatuhu avanamyate vilikhati vi upasargaha lik dhatuhu vilikhyate. Samyak Bhagini. Namaskar. Dhanyavadah. Dhanyavadah. So here V upasarga and hru dhatu. So hru dhatu becomes harati becomes hriyate. So vihriyate. Vihriyate and apakarot. Kshamyatam. Upakarot ityatra akarot. It is lang lakara form. So akriyata in karmani. Upakriyata. And vrit dhatu. So vrit becomes vartyate. And here the repha is there. Pari ityatra repha is there. So whenever repha rasha ruturashanam murtha iti jnayate. So repaha shakaraha punaha rikaraha yada bhavati tadanim nakaraha natvam bhavati. Na, it will becomes na. So viparinamyate. And here two upasargas are there, ni and ang upasarga. So nirakaroti, nirakriyate, vilikhati, avanamati. So there is no any special things. Agre gacchamaha. Idanim vakyamasti, saralam vakyamasti, tasya karmani katham parivartanam bhavati iti vaktavyam. Krishnamurti Mahodaya.
आं भगिनि उदाहरणं बालकः पठति बालकेन पठ्यते माता पचति मातृ इट इज तृतीया विभक्ति इट विल बी मात्रा इज तृतीया विभक्ति राइट अत्र पठ्यते पच्यते पच्यते सम्यक् बालकेन नम्यते भिक्षुकः भिक्षुकेन याच्यते सॉरी इज इट ओके रमया आगच्छति इट इज पास्ट ओके आगच्छति गम धातु आगम्यते रमया आगम्यते गुरुः पश्यति गुरु तृतीय विभक्ति दृश्यते इट इज गुरु तृतीय विभक्ति गुरुणा दृश्यते नद्या वह्यते so here वह धातु okay उह्यते it will becomes उह्यते धातु is वह धातु is वह but the कर्मणि रूप becomes उह्यते okay ma'am धन्यवादः मैम अग्रिममपि महोदय अस्तु अड्मिन् इति कस्य अस्ति अस्तु अनन्तरम् अवकाशं कल्पयामि PS कृष्णन् महोदय पित्रा उपविश्यते शिक्षकेन पाठ्यते रचकेन शाल्यते पुष्पाभिः वर्ध्यन्ते पुष्पाणि वर्धन्ते इति अस्ति सो तृतीया पुष्पैः वृध्यते सीतया नृत्यते भरतेन गीयते अग्रिममपि नेक्स्ट वन आल्सो महोदय ओके कोकिलेन कूज्यते हरिणा भ्रम्यते तेन खाद्यते तया ईक्ष्यते जलेन प्रवह्यते वहति उह्यते प्रोह्यते सम्यक् देवेन ज्ञायते सम्यक् धन्यवादः महोदय थैंक यू so here also pra is upasarga so akara and ukara it will become o iti kada आदेशः भवति उभयोः स्थाने आदेशः अस्ति so गुणसन्धि सूर्य उदयः सूर्योदयः in the same way pra uhyate prohyate अग्रे अत्र वाक्यानि सन्ति so somewhere the karmani forms are karmani sentence is wrong you have to correct the sentence and tell the answer here Parvati Bhagini माला गच्छति मालाभिः गम्यन्ते मालया गम्यते you can tell the only correct answer you can say kartari and correct karmani sentence माला गच्छति मालाभिः गम्यन्ते मालाभिः कथं भवति मालया गम्यते and पाचकः third only okay so पाचकः पाचकेन पच्यते शिष्यैः पठ्यते अहं अस्माभिः अहं मया
मया वन्द्ये मात्रा तर्जति मात्रा मया किं भवति? अहं वन्दे अहं तृतीय मया वन्दे इत्यस्य कथं भवति? वन्दे वन्द्ये वन्द्ये मया वन्द्यते इत्येव खलु? ओ ओ सॉरी क्षम्यताम् चिन्ता नास्ति। मात्रा तर्ज्यते मात्रा तर्ज्यते. So here कर्तरि whenever the purusha madhyama purusha karta is in prathama kshamyatam madhyama and uttama purusha, the kriya pada is also will be in madhyama and uttama purusha. But in karmani, if it is in madhyama purusha or uttama purusha, but kriya pada does not follow karta. So vandyate only. Aham vande maya vandyate. Agrimam api vadatu bhagini. धनिकः ददाति. धनिकेन दीयते. गायिका गायति गायिकया गीयते. नर्तक्यः नर्तकीभिः नृत्यते. शिशुना खाद्यते. भवत्या अट्यते. सम्यक्. धन्यवादः. धन्यवादः. So in all these sentences there is no karma pada. So so if you observe here, nartakyah nrityanti. Nartakyah, it is in plural, but the kriya pada nartaki bhi that will change, but kriya pada will becomes nrityate only, because in karmani prayoga kriya pada follows karma pada. So whenever there is no the karma pada is not given in the sentence, then we have to use the ekavachana form only. So that's why nartakibhihi nrityate. Agre koham mahodaya. नमो नमः भगिनी. नमो नमः. तै ज्ञायते. सः जानाति. सः जानाति. तेन ज्ञायते. सुदेशः पिबति. सुदेशेन पिब्यते. पीब्यते. शुद्धं रूपम् उक्तव्यं. सुदेशेन पिब्यते. पीयते. पीयते सारी. सुदेशेन पीयते. देवाः सन्ति. देवैः करेक्ट. देवेन देवाभ्यां देवैः सन्ति. करेक्ट. देवैः भूयन्ते इज करेक्ट, नो? देवैः भूयते. Oh, okay. Karma is not there. Yes. Okay. देवैः भूयते. अहं सहे. मया सह्यते is correct. Yes. मया सह्यते is correct. अग्रे. भारतीयः नदी पूजयति. भारतीयेन नदी नद्यो नद्यः नदी. भारतीयेन नदी पूजयते. नदीः it is बहुवचना. So अच्छा, नदीः. ओके, नदी हो जाएगा ना फिर. हाँ, इट विल बिकम नद्या नदीभ्याम नदी. नदीम. अच्छा, नद्याम नद्योः नदीः.
iti dvitiya khalu. So the sentences are in kartari. We have to change into karmani. So karta in tritiya vibhakti, karma pada in prathama vibhakti. So then it will become nadihi nadi. is nadi, nadyau, nadyaha. Nadi, nadyau, nadyaha. Okay, because it's a bahuvachana. Yes. Bharatiyena nadyaha pujayate. Pujyate kya? Nadyaha is bahuvachana. So pujayati, pujyante. Pujyante. Very interesting. Guru shlokan vadati. Guruna shlokaha vadyante. Here udyante. उच्यन्ते. ओके, वदति उच्यन्ते हो जाएगा. हाँ, वदति उद्यन्ते इति भवति. So गुरुना श्लोकाः उच्यन्ते. भ्राता उद्यानं गच्छति. भ्रातरे भ्राता भ्रातारो भ्रातारः भ्रातारं भ्रात्रा उद्यानः हो जाएगा. उद्यानम ओनली नपुंसक. ओके, बिकॉज इट्स नपुंसक. ओके, भ्राता उद्यानं गच्छन्ते. गम्यन्ते. उद्यानम एकवचन, राइट? एक, हाँ, सम्यक्. उद्यानं गम्यते. भ्राता उद्यानं गम्यते. वयं देवं नमामः. अस्माभिः देवः नम्यते. देवः नम्यते. भक्तः देवं सेवते. भक्तेन देवः सेव्यते. सम्यक् महोदय, धन्यवादः. धन्यवादः. एन्जॉयड इट. थैंक यू. अग्रे जयलक्ष्मी भगिनी. राम राम राम. जयलक्ष्मी भगिनी. अस्तु, अनन्तरम् अवकाशं कल्पयामि. स्वर्णा भगिनी. राम राम भगिनी. राम राम राम. छात्राः उत्तराणि लिखन्ति. छात्रैः उत्तराणि लिख्यन्ते. आरक्षकाः चोरं गृह्णन्ति. आरक्षकैः चोरः गृह्यते. सम्यक्. गृह्यते. दुर्जनः जनान् निन्दति. दुर्जनेन जनाः निन्द्यन्ते. नार्यः पुष्पाणि जिघ्रन्ति. नारीभिः पुष्पाणि घ्रादातु. जिघ्र्यन्ते. जिघ्रति, जिघ्रायते. सो पुष्पाणि जिघ्रायन्ते. घ्रायन्ते. ओन्ली घ्रायन्ते. त्वं शैत्येन कम्प्यसे. त्वया शैत्या कम्प्यते. शैत्येन इत्येव भवति. वै? शीतः पुल्लिङ्ग नपुंसक इति अस्ति वा भगिनि? न, अत्र शैत्येन इति किं तृतीया अस्ति. So the karma pada in kartari, the karma pada has to be in dvitiya, right? So dvitiya. Only you have to change the kriya pada and kartri pada here. Tvaya. I verified in
Ashtadhyayi about this Sheetam Shabda, Sheetam, only Pullinga and Napumsakalingam were there. Yes. So I was bit confused. Shaityena. Shaityena kampyate only. Because that is not karma pada here. Okay. Shaityena is not karma pada. Okay. Yes. I was thinking it is karma pada. So no. I was Shaityena confused. is not karma pada. So tvaya shaityena kampyate. Okay. धन्यवादः भगिनी. Okay. अग्रे कर्मणितः कर्तरि. पद्मा भगिनी. नमस्ते. राम राम. राम. भरतेन राज्यं त्यजते. भरतः राज्यं त्यजति. पुत्रः ताडयते. ताड्यते. Sorry. पिता पुत्रं ताडयति. अध्यापकेन पाठः पठ्यते. अध्यापकः पाठं पाठयति. पठ्यते is there. So पठति. पठति. अत्र not teaching. No, he is reading. पठति. आवाभ्यां वस्त्राणि क्षालयन्ते. आवां वस्त्राणि क्षालयतः. आवाम इति अस्ति. सो अहम् क्षालयावः. सम्यक्. आवां वस्त्राणि क्षालयावः. धनकैः भिक्षुकेभ्यः धनं दीयते. धनिकः धनिकैः is there. So धनिकाः धनं भिक्षुकान्. भिक्षुकेभ्यः you can use as it is. Okay. भिक्षुकेभ्यः ददति. ददति. सम्यक्. Why? Because धनिकाः is plural. So ददति. सम्यक्. अग्रिमं भगिनी. मात्रा पुत्राः प्रेष्यन्ते. माता पुत्रान् प्रेष्यति. प्रेष्यति इति वा अथवा प्रेषयति? प्रेषयति meaning she send. Yes. Send. प्रेषयति. लक्ष्म्या दूरवाणी श्रूयते. लक्ष्मी दूरवाणीं शृणोति. हरिणा आम्ररसं पीयते. हरिणः आम्ररसं पिबति. हरिणा. So हरिणा हरि शब्द. ओहो. हरिः आम्ररसं पिबति. त्वया व्याघ्रः दृश्यते. त्वं व्याघ्रं पश्यसि. अस्माभिः देवौ सेव्यते. सेव्येते. वयं देवौ सेवन्ति. सेवामहे. सम्यक्. वयं देवौ सेवामहे. धन्यवादः भगिनी. धन्यवादः. एवं किम् अद्य अभ्यासं कृतवन्तः. अत्र लक्ष्मीः इति रूपं भवति. लक्ष्मी शब्दः. लक्ष्मीः, लक्ष्म्यौ, लक्ष्म्यः इति भवति. अग्रे इतोपि तत्र तवतु, त इत्यादीनामपि अभ्यासः अस्ति. क्रमेण कुर्मः. सो अद्य किं ज्ञातवन्तः? तुदु धातोः रूपाणि एवं कर्मणि प्रयोगस्य अभ्यासाञ्च कृतवन्तः.
गृहकार्यं किम् इति चेत् तुद् धातोः रूपाणाम् अभ्यासः एवं अन्वयक्रमः तत्र we have completed till chapter 4 we have completed. So agrima you can take it as 5 and 6 कुर्वन्तु. तत्र कथं प्रश्नं कृत्वा questioning who is karta and what first we have to identify kriyapada. In the same akanksha kramena eva kriyapadam kartrupadam karmapadam, and if there are any visheshanas we have to ask the questions and identify how the anvaya can becomes like that. We have to practice that anvaya krama. Abhyasam kurvantu. Agrima varge pashyamaha. If it is possible 5 to 7 you can try. Prashnaha santi va? So some of the questions are in so kriyate. So for karoti kru dhatu it is kriyate hrasva, but for kri dhatu kri dravya vinimaye it is krinati in kartari, but kriyate the ikara is dirgha there in karmani kriyate. So if it is hrasva then kru dhatu, if it is dirgha then kri dhatu. माला इति एकवचनं तत्र परिवर्तितं. पाचकः एकवचनं कुत्र? पाचकेन इति भवेत् सम्यक्. पाचकः पाचकेन. अन्ये प्रश्नाः सन्ति वा? So WhatsApp group, so the link is given in the PDF Mahodaya. You can check there. अन्ये प्रश्नाः सन्ति वा? तर्हि अद्य समापयामः. The WhatsApp link is given in the chat. Please check. तर्हि समापयामः. अग्रिमपर्याये अन्वयक्रमस्य पञ्चम षष्ठ सप्तम पाठानाम् अभ्यासं कृत्वा गच्छन्तु. अग्रिमवर्गे कुर्मः. धन्यवादाः. राम राम राम.